एवमेव यत्र नायजिस्तु पूज्यन्ते इति मनुस्मृतौ प्रसिद्धो हि श्लोकभागः। तदनन्तरम् एवमस्ति, तस्मादेताः सदा पूज्या भूषणाच्छादनाशनैः भूतिकामैर्नरैर्नित्यम् सत्कारेषु उत्सवेषु च इति। एवं भूतिकामैः नरैः नार्यः सर्वदा उत्सवेषु तथा योज्याः इति अस्यार्थः। एवम् उत्सवस्य प्राधान्यं वेदैः पुराणैः साहित्योक्तिभिश्च बहुधा वर्णितमस्ति इति विरमामि। एवमेव यत्र नायजिस्तु पूज्यन्ते इति मनुस्मृतौ प्रसिद्धो हि श्लोकभागः। तदनन्तरम्